हरिः ओम्। अथ श्री शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरः शंभुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शंकरः शूलपाणिश्च खट्वांगी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांकी वृषभारूढ़ो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजंगभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारार्तिर्भगवान् प्रमथाधिपः मृत्युंजयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिर्बुध्न्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरसूरजः पाशविमोचनः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः शिवो महेश्वरः शंभुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शंकरः शूलपाणिश्च खट्वांगी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांकी वृषभारूढ़ो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजंगभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारार्तिर्भगवान् प्रमथाधिपः मृत्युंजयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिर्बुध्न्यो दिगंबरः
अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रहः शाश्वतः खंड पर सूरजः पास विमोचनः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्त भिदव्यग्रो दक्षाध्वर हरो हरः भगनेत्र भिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्ग प्रदोनन्तस्तारकः परमेश्वरः शिवो महेश्वरः शंभुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शंकरः शूलपाणिश्च खट्वांगी विष्णुवल्लभः शिपिविष्टो अंबिकानाथः श्रीकंठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकंठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांकी वृषभारूढ़ो भस्मोद्धूलित विग्रहः सामप्रियः स्वरमयस्त्रयी मूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजंगभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारार्तिर्भगवान् प्रमथाधिपः मृत्युंजयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिर्बुध्न्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रहः शाश्वतः खंड पर सूरजः पास विमोचनः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्त भिदव्यग्रो दक्षाध्वर हरो हरः भगनेत्र भिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्ग प्रदोनन्तस्तारकः परमेश्वरः शिवो महेश्वरः शंभुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शंकरः शूलपाणिश्च खट्वांगी विष्णुवल्लभः शिपिविष्टो अंबिकानाथः श्रीकंठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकंठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांकी वृषभारूढ़ो भस्मोद्धूलित विग्रहः सामप्रियः स्वरमयस्त्रयी मूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः
भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारार्तिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरसूरजः पाशविमोचनः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारीरन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्की वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारार्तिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुर्हिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरसूरजः पाशविमोचनः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः।